धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तथैतासां प्राकाराद्बहिरेव च अष्टदिक्षु तथैतासां प्राकाराद्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः सदनानि विराजन्ते नानावाहनहेतिभिः वज्रसालादग्रभागे सालो वैडूर्यनिर्मितः वज्रसालादग्रभागे सालो वैडूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैडूर्यभूमिः सर्वापि गृहाणि विविधानि च वैडूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्यो रथ्या महामार्गाः सर्वे वैडूर्यनिर्मिताः वीथ्यो रथ्या महामार्गाः सर्वे वैडूर्यनिर्मिताः वापीकूपतडागाश्च स्रवन्तीनां तटानि च वापीकूपतडागाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैडूर्यमणिनिर्मिता वालुका चैव सर्वापि वैडूर्यमणिनिर्मिता।